ॐ दुर्गादेवे नमः मङ्गर्षे मदी श्रवणकृतात् दुर्गास्तुति दुर्गे दुर्गप्रदेशेषु दुर्वाररिपुमर्दिनी मर्दयित्रि रिपुश्रिणा रक्षां कुरु नमोऽस्तु ते देवालये दुर्गे अरण्ये पर्वते जले सर्वत्रोपगते दुर्गे दुर्गे रक्ष नमोऽस्तु ते दुःस्वप्ने दर्शने घोरे घोरे निष्पन्नवन्दने महोत्पाते च नरके दुर्गे रक्ष नमोऽस्तु ते व्याघ्रोरगवराहानि निर्हादिजनसङ्कटे ब्रह्माविष्णुस्तुते दुर्गे दुर्गे रक्ष नमोऽस्तु ते ये च रामातरः सर्वं भूचराश्चातिरोहिता ये त्वां समाश्रितास्त्वां सं दुर्गे रक्ष नमोऽस्तु ते कंसासुरपुरे घोरे कृष्णरक्षणकारिणी रक्ष रक्ष सदा दुर्गे दुर्गे रक्ष नमोऽस्तु ते अनिरुद्धस्य रुद्धस्य दुर्गे पाणपुरे पुरा वरदे त्वं महाघोरे रक्ष नमोऽस्तु ते देवद्वारे नदीतीरे राजद्वारे च सङ्कटे पर्वतारोहणे दुर्गे दुर्गे रक्ष नमोऽस्तु ते दुर्गापञ्जरमेतत्तु दुर्गासारसमाहितं पठनस्तारयेत् दुर्गानात्रकार्याविचारण रुद्रबाला महादेवी क्षमा च परमेश्वरी अनन्ता विजया नित्या मातस्त्वम्पराजिता